प्रादुर्भावस्तबकः द्वितीयः लक्ष्मीसहस्रं ரெண்டாவது ஸ்தபகம். भजे दुक्ताम्बुदिं यत्र परिष्कर्तुं हरेरुहः कठिनं सुकुमारं च रत्नं प्रादुरभूद्वितां चतुर्मुखादीन् जगदम्बडिम्बां दुक्तैर्बहून् वर्धयितुं समृद्धैः भयपयोदेहे भवती दयालुः सत्यं प्रजज्ञे सककामधेन्वा द्वयोज्ज्वलं दुक्तपयोनिमध्ये महोद्वयं देवि सहोदियाय हरेरुरोभूषण मेघमासीत् अन्यर्चिरोभूषणम् अष्टमूर्तेः जीवं जीवं प्रत्युदारां समृद्धिं कर्तुं हर्तुं कञ्जदामेदमांसि सर्वं त्रातुं सत्कदम्बं पुराप्तेः सान्त्रीमूर्तिर्जायते दावकी स विश्वासेन नगं मुखं दवभयः सिन्दूरुदञ्चत्तदा सङ्गीत्वा विकलत्कलङ्गमबरं चन्द्राङ्कुरं शङ्करः न्यस्तं मस्तपदे विदुं प्रमदनो प्रथमनो नूनं पृशं न्यूनमिति अम्ब प्रंसयितुं स्तुवन्निवसिरः कम्बं रमे निर्ममे दातुं त्वां पुरुषोत्तमाय धनयां पद्मे गृहीतव्रतः प्रादात् कामकविमुदे सुमनसां पानीयमप्यम्बुधिः कञ्चित् सब्दिमनुत्तमं मघवते कल्पद्रुमं श्रेष्ठदं सर्वज्ञायसि तां शुकं दृढजडा वर्गाय दिक्वाससे हर्षादप्तोः अमृतकलशं द्वाददे देवशङ्कः श्रीमानुज्जैः शवसममरक्षमा पद्पदिसन्त्रमीशः द्वेषामेकं न किल जगृहे त्वां शुभामेव सार्ङ्गी भद्मे सारग्रहणनिपुणः पारिशेष् याद्ग्रहीतुं छायामुखे जननी चन्द्रमसि दवासीत् कल्पद्रुमपल्लवरुचिः करयोपदोच सौदो रसे वससि सम्पद नो दोणमित्या भ्रातृश्रियं सगभुवः परिबप्रदीति सुदादयः सन्तु तदाभिदो यदिः ध्रुवं भवत्यैव भवत्यभत्यवान् गुणारमे जाक्रदु विक्रमादयो गुणीमहोदार दयैव भूपतिः श्राम्यद्बन्नगवक्त्रकोडरमरुन् उन्नोर्मिसङ्कट्टनात् जाडित्योर्ध्वविशारिदुक्तकणिकां निष्पन्दपुष्पाञ्जलिः सिन्धुर्मन्दवसुन्धरा मृदुदयत् उन्दुं दचिच्चित्मना स्तुत्वा माधवमद्भुतामलपद त्वामम्ब कन्यामणिम् सिन्धुक्रोडस्तपुटविडुलन्मन्दलप्तावदारैः दुन्दुङ्गारैः त्वदुदयमहे दुन्दुभि श्रीमति श्रीः प्राञ्जोजज्ञा निलपडुनडोन् नाडिद प्रौढवीसि पल्लीहल्लीस कमलगयन् नन्दरुळ्ळीडहर्षाः बर्हं भ्रान्त्वा शिखुरमुददेहे उद्भवन्त्या भवत्या भक्तामन्द
शिदिपृदिसुरैः पन्नकाः स्विन्नकात्राः तत्कालैकोचिदमधिजुषः त्रासदस्त्यक्तशेष्टाः राजीवाक्षप्रणयिनि पृशं रज्जुदामप्यनैषुः आलोक्यत्रप्रभवदीमवदीर्णरूपम् पृष्टा मुदा सुमनसः सुमनप्रदानैः बिण्डीभवत्पिरकिलाम्ब भयपयोदेहे डिण्डीरकण्डनिवकैः सममाप्लवन्द अम्ब स्वयं त्वयि शिरात् अवतीर्णवद्या मन्दश्रम व्यपनयाय महासनानां श्रान्ता हि रज्जुकबली कृधि सङ्ग एव क्षीरोदरोदसि सनैः निलसच्चचार सान्द्रोत्कण्डमसृणमधुचित् सादरापाङ्गतारा श्रीश्रीभिः स्वसनविसरत् दुःखवीशिभिरक्तिः उद्वाहाख्यं कमपि भवति उत्सवं लप्स्यमाना मादस्तादो मधुरमनयन् मङ्गलस्नागकर्म सुदोदरिदमुद्भव सुरदरुच्चडान्दकदे मानोज्ञमणिमण्डपे महदिरत्नसिंहासने स्थिरं मणिसरोरुहे दृशससुन्दरी सेविता जयाय भवदीमहं जननि सन्ततं चिन्तये अभ्यर्नस्फुरदप्सरकरकृदैः उत्तामदुक्ताम्बुधिः स्वैरोश्रुध्वरवीशिका सत्कसरैः संवीसिदां सामरैः हस्तालङ्कृतपङ्कजाम् अभिनवा कल्पैर्न अनल्पैः शुभम् अम्ब त्वामुशशी स्मरामि जगदाम् आदङ्गकोलङ्कषाम् पूजासुस्ते त्वदीया मयि हरिदयिते स्थूललक्षाः कडाक्षाः यल्लिप्साव्यक्रभकात् अमरविरसिदैः अञ्जलीनां प्रभञ्जैः मन्दात्रिशोभदुस्तं कलशजलदिदेर्मध्यमुद्रुज्य वेलां प्राप्तैरेजे सरोजैरिव नवरजनी नायकालोकमूकैः अक्रे मुरारेः अरविन्दपीडे हरित्करीन्द्रैः अभिषिच्यमानाम् अवेक्षपुत्रीम् अखिलेश्वरीं त्वाम् आनन्दसिन्धौ निममज्जसिन्धुः प्रसममुदधिकन्ये वस्यदां दैवताना परमपुरुषवक्षः पीडमाडौ सकदैददमेन स्वैरकेलौ सदीनां न खलु निजिशिशूनां सन्निधिर्दृढहेतुः कलिदकलशसागरोर्मिकङ्गं कमपि मुकुन्दमखः कलिन्दजौहं कनकसुकृतपूषयत्वभा विदधिरधीवर मे सरस्वतीव द्युननी शिशिरं शिरपुरारेः भजदीन् दुर्भवति दयारसार्त्रं हृदयं मुरहु मुरहु हृदयं द्युदनी शिशिरं शिरपुरारेः भजदीन् दुर्भवति दयारसार्त्रं हृदयं मुरहु दुरप्रदीजेवाम् उषिदैव स्थितिरुद्भवानुरूपा
कमले दोषयितुं त्वां गान्धपूजान्नतर निशान्तमुभयन्ति प्रायच्छन्दोर्मिगस्तैः रत्नं रत्नगणम् अम्बुदिः हरणम् इति श्रीमद् वेङ्कटाद्रवरे विरचिते लक्ष्मीसहस्रे प्रादुर्भावस्तबकः द्वितीयः।